मौनव्याख्या प्रकटित परब्रह्मतत्त्वं युवानां वसिष्ठान्ते वसत् ऋषिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिल्मुद्रमानन्दरूपं स्वात्मा राममुदित वदनं दक्षिणामूर्तिमीडे विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मान।